ओ अचिन्त्य व्यक्त रूपाय निर्गुणाय गुणात्मने समस्त जगदाधार मूर्तये ब्रह्मणे नमः। ओम सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहि तेजस्विनावधीतमस्तु मा विद्विषावहि। ओम गुरु गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वर गुरु साक्षात् ब्रह्म तस्मै श्री गुरुवे नमः। गुरु चरण कमलेभ्यो नमः। श्री राम जय राम जय जय राम श्री राम जय राम जय जय राम श्री राम जय राम जय जय श्री राम जय राम जय जय राम। नमो नमः मित्राणि। अद्य अस्माकं चर्चा क्रमशः चर्चा भविष्यति ग्रहाणां प्रागतित्वं विषये। सूर्य सिद्धान्ते पंचविंशति षड्विंशति श्लोकयोः मध्ये कश्चन विशेष मतम् उपस्थापितम्। ग्रहाणां गतेः आधारः कः, ग्रहाणां गति कीदृशी वर्तते, तत्सम्बन्धी चर्चा अस्मिन् प्रसंगे भवति। यदि ग्रहाणां गति भवति न वा, ग्रह शब्दस्य यदि व्युत्पत्तिं पश्यामः, यः गृह्णाति स एव ग्रहः। कं गृह्णाति? नक्षत्रं वा राशिं यः गृह्णाति स एव ग्रहः इति आदेशः। वस्तुतः मित्राणि, सर्वादौ नक्षत्राणि कानि, कथं तेषां ज्ञानं भवति, तद् सम्बन्धी सर्वादौ वदामि। आकाशे बहवः स्थिरश्च कारकाः सन्ति। केचन तारकाः तारकाः, केचन स्थिर तारकाः भवन्ति। आकाशे चर स्थिर तारकानां स्थितिः अस्माभिः प्रायः दृश्यते, परन्तु ये चरकारकाः ते कदाचित् आकाशे अद्य अस्ति, श्वः नास्ति, परश्वः नास्ति। तेषां दर्शनं यदा कदा भवति तर्हि ते गम्यमाना आकाशे दृश्यन्ते। ये स्थिरतारकाः सन्ति, स्थिरतारकाः ये सन्ति, तेषां स्थितिः आकाशे प्रायः तथैव दृश्यते। यथा अद्यतनीय आकाशः अस्माकं सम्मुखे भवति, प्रायः तथैव आकाशः श्वः अपि भविष्यति। प्रायः शब्दस्य को अर्थः मित्राणि अत्र? यतो हि आकाशस्य यः भागः रात्रौ सूर्यास्तात् अग्रिम सूर्योदयं यावत् अस्माभिः दृश्यते, पुनः श्वः स एव भागः तद्वतेव, प्रायः तद्वतेव। प्रायः इत्युक्ते किञ्चित् अन्तरं कदाचित् भवितुमर्हति। यतो हि भूभ्रमणमपि भवति। भूभ्रमणं यदा भवति तदा सूर्यपरितः भ्रमणं भवति। सूर्यपरितः भ्रमणं भवति, तेनैव अस्माकं सम्मुखे यानि स्थिरतारकानि सन्ति तेषां स्थितिः अपि परिवर्तनं, तेषां स्थितौ अपि परिवर्तनम् अस्माभिः दृश्यते। वस्तुतः आकाशे यानि स्थिरतारकानि सन्ति, यानि स्थिरतारकानि दृश्यमानानि सन्ति, तेषां संज्ञा अस्माभिः दीयते नक्षत्रम्। न क्षरति इति नक्षत्रम्, न गच्छति इति नक्षत्रम्, न भ्रमति इति नक्षत्रम्, न अटति इति नक्षत्रम्।
ए- एताः सर्वाः परिभाषाः सर्वा परिभाषा नक्षत्राणां कृते अस्माभिः प्रयुज्यते। तर्हि न चलन्ति, न गच्छन्ति, न भ्रमन्ति, न अटति, तर्हि या, यानि नक्षत्राणि सन्ति तानि न चलन्ति। तर्हि नक्षत्र शब्दः अत्र रूढात्मकः, स्थिरतारकानां कृते रूढात्मकः। अयि भो मित्राणि, नक्षत्राणि न चलन्ति इति उद्घोषः प्रायः लभ्यमानं भवति, परन्तु वास्तविकदृष्ट्या तथा नास्ति। नक्षत्रेषु अपि किञ्चित् गति भवति। नक्षत्रेषु या गति भवति सा स्वल्प स्वल्पतरा स्वल्पतरा गति भवति। तस्य स्वल्पतरा गतेः ज्ञानम् एकस्मिन् जन्मनि भवितुं नार्हति। अतः तेनैव कारणेन अस्माभिः उच्यते नक्षत्राणि तु न चलन्ति, नक्षत्राणि न चलन्ति इति व्यवहारे अपि दर्शनं भवति। यतोहि श्वः वा परश्वः वा शतवर्षेषु नक्षत्राणां दर्शनम् अस्माभिः कृतं, परन्तु परिवर्तनं न दृष्टम्। आकाशदर्शने नक्षत्राणां भेदः अपि दृष्टम्, परन्तु यतोहि यः भागः अद्य दृश्यते ततः अशीत्यादिक 100 अनन्तरे स भागः न दृश्यते। तस्य पृथक् भागस्य दर्शनम् अस्माभिः क्रियते। तेन किं जायते? तेन जायते यत् यतोहि यः प्रायः मया पूर्वमेव उक्तम्, अद्य यः भागः अस्माभिः आकाशे दृश्यमानं भवति, श्वः प्रायः स एव भागः आकाशे भवति। तस्य आकाशस्य दर्शनं प्रायः तद्वत् एव। तर्हि वृत्तसंहितायाम् अस्मिन् प्रसङ्गे विशेषेण वराहमिहिरेण लिखितं। वराहमिहिर एतस्मिन् विषये नक्षत्राणां संचरण विषये भवति। नक्षत्राणां संचरण विषये किमपि विशेषेण लिखितं। तस्य अभिप्रायः भवति यानि नक्षत्राणि भवन्ति तानि सर्वाणि एव सत् वर्षेषु तेषां स्थितौ परिवर्तनं भवति। यथा सप्तर्षि नक्षत्राणां स्थितिः आकाशे अद्य भवति, श्वः तथा नास्ति। श्लोकं पश्यामि, ध्यानेन शृण्वन्तु एकवारम्। वृत्तसंहितायां श्लोकोऽयम् उद्धृतः। तर्हि अस्मिन् श्लोके किं लिख्यते? सप्तर्षि 4 अध्याये श्लोक संख्या 4। श्लोकं प्रेषयामि, अधुना पश्यन्तु। एकस्मिन् ऋक्षे शतं ते चरन्ति वर्षाणां प्रागुदीयतोः अपि विवरात् ऋजून् नयति तत्र संयुक्ताः। एकस्मिन् ऋक्षे शतं ते चरन्ति वर्षाणां। श्लोकोऽयं सप्तर्षीणां नाम कृते लिखितः, प्रदर्शितः वा। तर्हि सप्तर्षयः ये सन्ति ते आकाशे शतं वर्षेषु एकस्मिन्नेव नक्षत्रे तेषां स्थितिः। तदा
प्राग उदीयतः अपरिऋज्जुवत् नयति तत्र संयुक्ताः नक्षत्राणां संयुक्ता भूत्वा सप्तर्षयः तर्हि दृश्यमानाः सत्सत्वर्षेषु तेषां दर्शनं तत्र अस्माभिः कर्तुं शक्नुमः। इतोपि कमलाकर भट्टेन अपि एतस्मिन् विषये किञ्चित् उक्तं। कमलाकर भट्ट महोदयः अपि ध्रुवस्य भ्रमणम् अस्ति इति स्वीक्रियते। सूर्यसिद्धान्ते अपि तस्य चलनम् अस्ति इति उद्घोषेण अयनांशानां साधनं प्रतिपादितम्। अग्रे चर्चा एतस्मिन् विषये भविष्यति एव। अतः निष्कर्षत्वेन किं ये न चलन्ति इत्यस्य अभिप्रायः अस्ति मानव जीवने तेषां चलनस्य दर्शनं कदाचित् भवितुं नार्हति। अनेन उच्यते नक्षत्राणि न चलन्ति। नक्षत्राणि कानि? यानि नक्षत्राणि आकाशे स्थिरतारकानाम् आकृति विशेषेण भवति तेषामेव संज्ञा नक्षत्राणि अस्माभिः दीयन्ते। प्रायः 27 नक्षत्राणि वा 28 नक्षत्राणि इति श्रूयन्ते। तर्हि 27 नक्षत्राणि तदा एतस्मिन् सूत्रे अश्विन्यादितः रेवत्यन्तम्। यदा 28 नक्षत्राणि स्वीक्रियन्ते तदा साभिजितेन 28 नक्षत्राणि भवन्ति इति। अत्र 27 नक्षत्राणि अश्विनी नक्षत्रादारभ्य रेवत्यन्तम्। तर्हि अश्विनी नक्षत्रस्य नाम अश्विनी किमर्थमेव? अन्येषां नाम उल्लेखः यदा कृतः तदा तेषां किमपि वैशिष्ट्यं वा संज्ञार्थमेव प्रयुक्तं शब्दोऽयम्। अश्विनी शब्देन कोऽपि विशेषार्थः अस्ति वा केवल संज्ञार्थं? यथा मम नाम नरेशः, केवल संज्ञार्थमेव मम पितामहेन प्रदत्तोऽयं नामकरण संस्कारे मम कृते प्रदत्तः, तैः प्रदत्तम् एतस्य नाम नरेशः भविष्यति। तर्हि तद्वदेव तेषामेव नक्षत्राणां संज्ञापि तथा अस्ति वा, या इतोपि कश्चन सारः तत्र अस्ति? तदा तस्मिन् विषये उच्यते नक्षत्राणाम् आकृति द्वारा एव तेषां नाम उद्घोषः क्रियते। यथा अश्विनी नक्षत्रे त्रीणि नक्षत्राणि भवन्ति, एवं पश्यन्तु। एवं एकः तारा अत्र अस्ति, एकः अपरश्च तारा अत्र अस्ति, तृतीयः तारा अधस्थले। अनयोः मेलनं यदि क्रियते चेत् तदा अश्वमुखस्य निर्माणं भवति। अश्वमुखस्य निर्माणेन किं भवति? तस्य एव संज्ञा अश्विनी भवति। एवमेव भरणी नक्षत्रे योन्याः आकृति आकाशे भवति। तत्रापि तस्मिन् अपि नक्षत्रे 27 त्रयः तारकाः तस्मिन् अपि नक्षत्रे भवति। यथा शतभिषा नक्षत्रे शततारकाः तत्र भवन्ति, एवमेव प्रकारेण नक्षत्राणाम् आकृति निर्दिष्टा। तेषां विषये अपि चर्चा अग्रे सूर्यसिद्धान्ते एव भविष्यति। इतोपि चित्राणि वर्गे वा समूहे प्रेषयामि, तेन नक्षत्राणां स्वरूपः कथं ज्ञातुं शक्नुमः तन्सम्बन्धि ज्ञानम्। अस्मिन् प्रसङ्गे ज्ञानेश्वर
ज्ञानेश्वर उमेशपुरी महोदयेन ज्ञानेश्वर तेषां संज्ञा विशिष्ट संज्ञा तर्हि उमेशपुरी महोदयानां नक्षत्र ज्ञानमिति इति ग्रन्थः कश्चन ग्रन्थः अस्ति। तस्मिन् ग्रन्थे नक्षत्राणां विषये विशेषरूपेण तत्र प्रतिपादितम्। तत्र नक्षत्राणाम् उदयकालः कः, अस्तकालः कः, कस्मिन् समये कस्मिन् मासे कस्मिन् समये नक्षत्राणां दर्शनं कुत्र भवितुम् अर्हति, कुत्र द्रष्टुं शक्नुमः, तेषां स्थितिः आकाशे, तत्सम्बन्धी चर्चा तस्मिन्नेव ग्रन्थे भवति। नक्षत्र ज्ञानम् उमेशपुरिना लिखितम्। अतः अनेन किं ज्ञायते, अनेन ज्ञायते 27 नक्षत्राणि वा 28 नक्षत्राणि वा भवन्तु, तेषां स्थिति आकृति द्वारा एव गण्यते। अत्र अभिजित नक्षत्रस्य नाम उल्लेखः किमर्थं कुर्मः वा किमर्थं न कुर्मः, करणीयम् अस्ति न वा, तदतु यः प्रयोगकर्ता अस्ति तेषाम् एव आधारीभूतः। परन्तु नक्षत्रम् अभिजित नक्षत्रं किं भवति तत्सम्बन्धी चर्चा तु उपस्थापनीया एव। उत्तराषाढा नक्षत्रे अभिजित नक्षत्रस्य स्थानम् उत्तराषाढायाः पश्चात् भवति। श्रवणस्य प्राक् एव उत्तराषाढा श्रवणयो मध्ये अभिजित नक्षत्रस्य मानं भवति। तर्हि अभिजित नक्षत्रस्य मानं भवति इत्यनेन उत्तराषाढा नक्षत्रे अंतिम चरणस्य यः मानं भवति, श्रवण नक्षत्रस्य प्रारंभिक तिथ्यांश यः भागः अस्ति, अनयोः सम्मिल्य कालः अभिजित नक्षत्रस्य कालः भवति। नक्षत्राणां षष्टि घट्यात्मकं मानं भवति। कदाचित् स्थिति विशेष स्थिति द्वारा एव नक्षत्राणां कालः अधिकः अपि भवितुमर्हति। यतोहि मन्ये अश्विनी नक्षत्रारम्भः अद्य, तर्हि पुनः ते भरणी नक्षत्रस्य यदा आरम्भः प्रवेशः वा भवति, तयोः अश्विनी भरणी नक्षत्रस्य प्रारम्भकालयोः भेदः षष्टि घट्यात्मक तुल्य नास्ति, ततः अधिकमस्ति, न्यूनमस्ति। पंचांगे नक्षत्रस्य या स्थिति अस्माभिः दृश्यते सा स्थितिः भवति चन्द्रस्य एव। वस्तुतः मित्राणि 27 नक्षत्रेषु ग्रहाः चलन्ति, सूर्यादि नवग्रहाः चलन्ति, परन्तु चन्द्रस्य एव स्थिति द्वारा चन्द्रस्य स्थिति द्वारा एव नक्षत्रं पंचांगे लिखितम्। अश्विनी नक्षत्राद् आरभ्य रेवत्यन्तं 27 नक्षत्रेषु उत्तराषाढा नक्षत्रस्य अंतिम चरणे श्रवणस्य प्रारंभिक तिथ्यांश भागे तिथि शब्देन 15 संख्याया ग्रहणं क्रियते। उत्तराषाढा नक्षत्रस्य अंतिम चरणे श्रवण नक्षत्रस्य प्रारंभिक तिथ्यांश भागे यदि उत्तराषाढायाः मानं षष्टि घट्यात्मकं स्वीकुर्मः, तदा अंतिम चरणस्य मानं भवति 46 घटितः आरभ्य षष्टि घटिं यावत् भवति अंतिम चरणस्य मानम्। अर्थात् तद्मानं भवति अभिजित नक्षत्रस्य। एवमेव षष्टि घटी तुल्य यदि श्रवण नक्षत्रस्य मानं स्वीकुर्मः चेत् तदा
पंचदश संख्या विभज्यते सति चत्वारः, अतः चत्वारः घटिका। तर्हि प्राके उत्तराषाढाया अंतिम चरणे पंचदश घटिकाः, श्रवण नक्षत्रस्य प्रारंभिक चत्वारः घटिकाः, अनयोः सम्मिल्य नवदश घटिकाः मानतुल्य भवति अभिजित नक्षत्रस्य। परन्तु तद्मानं तस्मिन् माने ह्रासवृद्धिश्च भवितुमर्हति। तस्य आधारभूत भूत नक्षत्रं भवति उत्तराषाढा श्रवणं च। उत्तराषाढायां माने यदि वृद्धि स्यात् कदाचित् मन्ये चतुष्षष्ठी घटितुल्य उत्तराषाढायां मानम्, तदा चतुर्भिः विभज्यते चेत् उत्तराषाढाया नक्षत्रे चतुर्भिः विभज्यते, तदा षोडश कलात्मकम् अर्थात 49 घटितः चतुष्षष्ठी घटी पर्यन्तं मानं भवति उत्तराषाढायाः अंतिम चरणे अभिजित नक्षत्रस्य। तर्हि अत्र षोडश घटिकाः, अन्तिमे षोडश घटिकाः उत्तराषाढा नक्षत्रेण प्रदत्ता अभिजित नक्षत्राय। एवमेव श्रवण नक्षत्रे अपि तथैव मानं षष्ठी घटी तुल्य भवति, ततः चत्वारः एव घटिका प्राप्ता। अत्र षोडश घटिका उत्तराषाढायाः मानं चतुष्षष्ठी घटी तुल्य अस्ति। अनेनेव अन्तिमे षोडश घटिका प्राप्ता। श्रवण नक्षत्रे षष्ठी घटी तुल्य नक्षत्रस्य मानं भवति, ततः पंचदशतमो भागः चत्वारः घटी तुल्य। अन्योः षोडश घटिकायां यदि चत्वारः घटिका युज्यते चेत् तदा 20 घटिका तुल्य। 20 घटिका तुल्य अभिजित नक्षत्रस्य मानं। तर्हि अनेन ज्ञायते यत् अभिजित नक्षत्रस्य मानं प्रायः 9-10 घटिका तुल्य भवति, परन्तु ततः अधिकं न्यूनं वा भवितुमर्हति। तस्य आधारः भवति उत्तराषाढा नक्षत्रस्य मानं, श्रवण नक्षत्रस्य मानं च। अनयोः मानयोः आधारेणेव श्रवण नक्षत्रस्य मानं भवितुम् अर्हति। अयि भौमिकानि अभिजित नक्षत्रस्य आकाशे स्थितिः अस्ति न वा, तस्य दर्शनं भवितुम् अर्हति। अभिजित नक्षत्रस्य तस्य आंग्ल भाषायां नाम भवति वेगा, VEGA, वेगा। यदि आधुनिक जीपीएस द्वारा मोबाइल यंत्रे बहवः एप्लिकेशन् सन्ति, तेषाम् आधारेण नक्षत्राणां दर्शनं भवितुमर्हति। तदपि उपस्थापयामि कालान्तरे। सद्य केवल शास्त्र प्रयोगः एव क्रियते, व्यावहारिक प्रयोगः अन्यस्मिन् दिने करिष्यामि। अभिजित नक्षत्रस्य मानं प्रायः 9-10 घट्यात्मकः, ततः अधिकं मानं वा न्यूनं मानमपि भवितुम् अर्हति, यतोहि तस्य आधारः भवति उत्तराषाढा नक्षत्रस्य, श्रवण नक्षत्रस्य च मानं भवति। तर्हि 27 आकृति अस्ति वा 28 आकृति अस्ति, तद उद्घोषितः। सप्तर्षीणां स्थिति अपि, सप्तर्षीणां गणना अपि तद्वदेव। सप्तर्षि चाराध्यायवृत्त संहितायां द्रष्टुं शक्नुमः। सप्तर्षीणाम् आकाशे कश्चन कार्यः तेषां कृते सप्तर्षीणां कृते प्रदिष्टः। तद् कार्यं किम्? तद् कार्यम् अस्ति 24 होरात्मके काले
ध्रुवतारा यदि अत्र अस्ति तर्हि सप्तऋषयः अत्र मन्ये पञ्च अस्ति, सप्त सप्त गणयन्तु, सप्त सन्ति, एते सप्तऋषयः सन्ति इति मन्ये। अत्र किं भवति? ध्रुवस्थानं। तर्हि सप्तऋषीणां कार्यमस्ति तेषां परितः सञ्चरणं भवति 24 होरात्मके काले। अर्थात यदि नक्षत्राणां स्थितिः अत्र अस्ति तदा श्वः अत्र स्थितिः 24 होरात्मकम् अनन्तमेव भवति। अतः तेषां कार्यमस्ति। तद् कार्यं किं? ध्रुवपरितः भ्रमणं करोति आदिने। एवमेव सप्तऋषीणामपि नक्षत्रेषु केचन एते सप्तऋषयः अपि नक्षत्राणि एव तद् इति चिन्तयन्ति, विचिन्वन्ति च। यतोहि एतस्मिन् प्रसङ्गे सूर्यविज्ञप्ति चन्द्रविज्ञप्ति नामक जैनग्रन्थयोः नक्षत्राणाम् आकृति शताधिकाः, परन्तु आधुनिकदृष्ट्या ये आधुनिकाः वैज्ञानिकाः सन्ति, IAA इंटरनेशनल एस्ट्रोनॉमी एसोसिएशन नासातः संबन्धिता संस्था वर्तते। इंटरनेशनल एस्ट्रोनॉमी एसोसिएशन द्वारा 88 आकृतयः आकाशे नक्षत्रेण गृह्यमानम् अस्ति। तर्हि कॉन्सुलेशन आंग्लभाषायां शब्दः प्रयुज्यते। कॉन्सुलेशन शब्दस्य अभिप्रायः अस्ति स्थिरतारकानां निश्चिताकृति या अस्ति तस्य नाम उद्घोषः क्रियते कॉन्स्टेलेशन्स नक्षत्रम्। तस्य एव अभिप्रायः अस्ति राशि अपि स्थिरतारकानां मेलनेन अस्ति। अतः राशीनामपि आकृति तैः स्वीकृतं। तैः नाम IAA 88 वा 88 आकृतयः आकाशे अनुमनन्ति। अत्र ध्यानेन गंभीर विषयोऽयं विद्यते खलु। अनेनैव बहु ध्यानेन श्रोतव्यम्। आकाशे यानि स्थिरतारकानि भवन्ति तेषां निश्चिताकृति द्वारा नक्षत्राणां ज्ञानं भवितुमर्हति, स्थितेः दर्शनं भवितुमर्हति। तर्हि 28 आकृतयः नक्षत्राणाम्। एवमेव 12 राशीनां तदा 28 नक्षत्रेषु यदि 12 संख्या युज्यते चेत् तदा 40 संख्या। एवमेव सप्तऋषीणामपि एकाकृति 140। एवमेव प्रकारेण संख्यायाः गणना कर्तव्या। सा च का संख्या तत्र कुत्रचित् एकस्मिन् स्थाने मया न दृष्टं। तस्य गणनायाः संख्यायाः ज्ञानं कुत्रचित् लभ्यते, मया न दृष्टम् अद्यावधि पर्यन्तं। परन्तु नक्षत्राणां संख्या 28, तदा 12 राशयः, सप्तऋषि, एवमेव अन्येषामपि कुत्र कुत्र पृथक् पृथक्तया स्थितिः भवत्येव। तर्हि नक्षत्राणाम् इत्यनेन अर्थः ये स्थितकारकाः न चलन्ति तेषाम् एव आकृति। चित्रकारः कथं चित्रं निर्मीयते? तदा सः वदति एकस्मिन्नेव स्थाने एकस्मिन्नेव स्थितौ सम्यक्तया मूर्तिवत् उपविशतु। यदि वारं वारं शरीरस्य आन्दोलनं भवति तदा चित्रकारः वदति
चित्रस्य निर्माणं सम्यक्तया न भवति, चित्रस्य निर्माणं सम्यक्तया न भवति। अनेनैव कारणेन चित्रकारेण उक्तं कि एकस्मिन् स्थाने मूर्तिवत् सम्भूय तिष्ठतु। एवं तर्हि तेनैव सम्यक्तया चित्रस्य निर्माणं भवितुमर्हति। तेनैव अस्माभिः ज्ञायते ये स्थिरतारकाः आकाशे सन्ति तेषां सम्यक्तया मेलनेनैव तेषाम् आकृतेः ज्ञानं भवितुमर्हति। स्थिरतारकाः न सन्ति चेत्, शतकाः तारकाः सन्ति चेत् तदा आकृत्याः निर्माणं सम्यक्तया न भवति, आकृतेः ज्ञानं कदापि न भवति। अतः नक्षत्राणां ज्ञानेन अनेनैव प्रकारेण क्रियते। तद्वदेव राशीनामपि ज्ञानम्। यतोहि राशि इत्यनेन नक्षत्राणां मेलनेन निश्चिताकृतिः भवति। नक्षत्राणां मेलनेन इत्यस्य अभिप्रायः अस्ति अश्विनी भरणी पादमेकं मेषः। एवमेव प्रकारेण कृतिकायाः त्रयः पादावशिष्टा। कृतिका रोहिणी नक्षत्रस्य 4 पादा, मृगशिरार्थं मृगशिरा नक्षत्रस्य पादद्वयम्, आहत्य 9 पादाः। तर्हि वृषराशेः क्रियते। एवमेव प्रकारेण राशीनामपि ज्ञानं भवति। परन्तु आकाशे कथम्? अश्विनी नक्षत्रे अश्वमुखस्य निर्माणं जातम्। भरणी नक्षत्रस्य योन्याकृता आकृति। एवमेव कृतिकायाः किंचित आकृति स्वीक्रियते चेत् तदा मेषस्य स्थिति, मेषस्य दर्शनं भवितुमर्हति। वस्तुतः मेषस्य यद् मुखं तद् भवति अश्विनी नक्षत्रस्य एव। अश्वमुखं मेषराशौ सह तद्मुखं भवति मेषस्य। एवमेव आकृति तद्वदेव। अरे किं भो, अश्विनी नक्षत्रेषु अश्वमुखं मुखं स्वीकृतं, मेषराशौ समुखः, किमर्थं मेषमुखः भवति? आकृति तु केवल चिह्नितं भवति, केवल ज्ञानाय तस्य प्रयोगः भवति आकृतेः। तदा उच्यते 12 राशीणाम् आकृति ज्ञानाय कश्चन सारावल्यां श्लोकः उपदिष्टः। कुम्भधरो नरोऽथ मिथुनं वीणा गदा भिन्नरौ, मीनो मीनयुगं धनुष्य सधनु पश्चाशरीरो हयः, एणास्यो मकरः प्रदीपसहिता, कन्या च नौ संस्थिता, शेषो राशिगणः स्वनाम सदिशो, दत्तो तुलाभितुलाम्। कुंभधरो, कुंभराशौ कुंभं धरति नरः आकाशे, तेषां दर्शनं भवति। कुंभधरो नरोत् मिथुनं वीणा गदा भिन्नरौ, वीणा गदा भिन्नरौ हस्ते, भिन्नरौ युगल आकाशे, स्त्री पुरुषयोः आकृति आकाशे दिग्गोचरी भवति। पुरुषस्य हस्ते गदा, स्त्रियाः हस्ते वीणा। अनयोः मिथः एकस्य हस्ते अपरस्य हस्तं स्वीकृत्य तर्हि आकाशे नित्यमानं दृश्यते मिथुन राशेः स्वरूपं। स्त्री पुरुषयोः संबंधः आकाशे, साक्षात् आकाशे लभ्यमानं भवति। अतः युग शब्दः यथा युग शब्दः प्राक् यदा अस्माभिः गृहीतः तस्मिन्नेव काले मया उक्तं युगल वा मिथुन राशि कृते, युग्मः वा
मिथुन राशि कृते अपि प्रयुक्तः यतो हि तयोः स्त्री पुरुषयोः योगः। कुंभ राशौ हस्ते हस्ते कुंभाः धारितः नरः, मिथुन राशौ वीणा गदा भिन्नरौ, मीनो मीन युगम, मीन राशौ मीनयोः युगम भवति, अपरस्य दिशि मुखम भवति अनयोः, मीनो मीन युगम धनुष्य सधनु, धनुराशौ धनु सहितः पुरुषः अस्ति, पश्चात् शरीरो यः, यस्य धनुराशौ एव अधा भागः अश्वस्य, पूर्वभागः पुरुषस्य, यस्य हस्ते धनो अस्ति, धनो युक्तः पुरुषः, पूर्वार्धे अधा भागे अश्वः, कुंभधरो नरोऽथ वीणो वीणा गदा भिन्नरौ, मीनो मीन युगम धनुष्य सदनु, पश्चात् शरीरो हयः, एणास्यो मकरः प्रदीप सहिता, एणास्य, एणा नाम मृग, मृगस्य अस्य यस्य, मृगस्य अस्य यस्य सह राशि अस्ति मकर राशि, मकर राशौ मुखं भवति मृगस्य, अधा भागः अस्ति मकरस्य, क्रोकोडाइल, पृष्ठभागः क्रोकोडाइल इत्यस्य अस्ति, प्रारंभिक स्वरूपः अस्ति मृगस्य एव, अतः एणास्यो मकरः, मकर राशौ एणायाः मुखं, पृष्ठभागः मकरस्य, प्रदीप संहिता कन्या च नौ संस्थिता, नौकायां कन्या उपविश्य हस्ते प्रदीपः, दीप सहितः कन्या, प्रदीप शब्दः अत्र किमर्थं, यतो हि अद्यापि तस्य दर्शनं, श्वः अपि वारं वारं तेषां दर्शनम्, अतः प्राह शब्दात् प्रदीप सहिता इति, यतो हि दीपस्य कालः सर्वाधिकं तु एक दिनात्मकम्, किंचित् होरात्मकम्, यदि अखंड ज्योति यथा नवरात्रे अधिकतम नव, इतोपि कुत्र कुत्र कस्मिन् कस्मिन् अपि स्थान विशेषे अखंड ज्योति बहु वर्षेभ्यः प्राक् आरभ्य अद्यावधि पर्यन्तं चलति। अत्र प्रदीप शब्देन किं ज्ञायते, यथा अद्यापि दर्शनं भवति, श्वः अपि दर्शनं भवति, अनेनैव कन्यायां स्वरूपः कः, कन्याया हस्ते दीपः, सा कन्या नौकायाम् उपविष्टः। तर्हि पुनः एकवारं कुंभराशौ हस्ते कुंभं स्वीकृत्य, मिथुन राशौ हस्ते अनयोः हस्ते स्त्री पुरुषयोः हस्ते वीणा गदा भिन्नरौ, मीन युगम, मीनानां युग्मं भवति, मीन राशौ मीनो युगम धनुश्च सधनु, पश्चात् शरीरो हय, धनुराशौ किं, धनुराशौ हस्ते पुरुषस्य हस्ते धनु अस्ति, पृष्ठभाग अश्वस्य, तर्हि एणास्यो मकरः प्रदीप सहिता, मकर राशौ मृगस्य मुखं, पृष्ठभाग मकरस्य, एणास्यो प्रदीप संहिता कन्या च नौ संस्थिता, नौकायां कन्या उपविष्टः, उपविश्य हस्ते दीपं स्वीकृत्य तेषां स्थितिः आकाशे भवति, कन्या च नौ संस्थिता, शेषो राशिगणः स्वनाम सदृशो दत्ते तुलां, शेष राशिगणः स्वनामवत्, यथा वृषभ राशि वृषभस्य स्वरूपः, सिंह राशौ सिंहस्य स्वरूपः, एवमेव अन्येषां राशीनाम् आकृति तद्वतेव यथा नाम उद्घोषः। तर्हि तुलायामेव तुलाधारितः पुरुषः, तुलायां तुलाधारितः पुरुषः, तर्हि अनेनेव श्लोकेन वा आकाशे आकृति द्वारा राशीनां
राशि कहा तद संबंधी ज्ञानं भवितुमर्हति। अतः राशीनां ज्ञानाय श्लोकोऽयं महत्वपूर्णं विद्यते सारावल्यायाः। तर्हि श्लोकमपि प्रेषयामि। ये श्लोका मया मया उपस्थापिता तेषां समूहे प्रश्नं करोमि। अतः अद्य कक्षा यदा आरब्धा ततः आरभ्य एतावत्पर्यन्तं नक्षत्राणाम् आकृतेः सम्बन्धी चर्चा, राशीनाम् आकृति संबंधी चर्चा। 27 नक्षत्राणि सन्ति वा 28 सन्ति, तयोः अभेदः ज्योतिषशास्त्रदृष्ट्या अस्मिन् प्रसंगे ग्रहाणां गति प्रसंगे तदा किमुच्यते, आकाशे 27 नक्षत्राणि वा 28 नक्षत्राणि स्थितानि, तेषाम् आकृति द्वारा एव राशीनां निर्माणम्। अतः भागणः शब्दः अपि नक्षत्राणां समूह कृते उपदिष्टः, राशीनां कृते अपि स एव शब्दः। भा शब्दः नक्षत्राणां कृते अपि राशीनां कृते अपि, ऋक्ष शब्दः राशीनां कृते अपि नक्षत्राणां कृते अपि संयुक्तत्वेन गृहीतम्। अतः अश्विन्याद आरभ्य रेवत्यन्तं वा मेषादारभ्य मीनान्तम् अनयोः गणित दृष्ट्या अभेदः, परन्तु फलित दृष्ट्या वा स्थिति दृष्ट्या भेदः। कथं तदा अस्मिन् श्लोके तस्य ज्ञानं भवितुमर्हति। पश्चात् व्रजन्तोति जवान नक्षत्रै सततं ग्राः। सूर्य सिद्धांत श्लोक संख्या 25। पश्चात् व्रजन्तोति जवान नक्षत्रै सततं ग्राः, जीयमानास्तु लम्बन्ते तुल्यमेव स्वमार्गाः। पश्चात् व्रजन्तः, पश्चात् व्रजन्तः नाम पश्चात् गच्छन्तः, पश्चिम दिशि गच्छन्तः। किमर्थं गच्छन्तः? अतिजवात्, अतिज नामक वात इत्युक्ते प्रवह वायुना, ग्रह प्रवह वायुना ग्रह पश्चात् गच्छन्ति। कथं नक्षत्रैः सततं ग्राः, नक्षत्रैः सह नक्षत्राणि अपि पश्चिम दिशि गच्छन्ति, तेषु नक्षत्रेषु उपविष्टः ग्रह अपि पश्चिम दिशि गच्छति इति दृश्यमानं भवति। पुनः एकवारम् एतस्य दर्शनमपि श्वः उपस्थापयामि, कथं तस्य प्रयोगद्वारा आकाशदर्शनेन तस्य ज्ञानं कथं भवितुमर्हति। अद्य उपपत्तौ पश्यामः एकवारम्। ग्रहा किं कुर्वन्ति? पश्चात् गच्छन्ति, नक्षत्रैः सह सततं नक्षत्रैः सह, निरन्तर नक्षत्रैः सह नक्षत्राणि तु पश्चिम दिशि गच्छन्ति। ग्रहा नक्षत्रैः सह पश्चिम दिशि गम्यमानं दृश्यते। जीयमाना तु लम्बन्ते तुल्यमेव स्वमार्गाः। परन्तु मन्ये अद्य चन्द्रः अश्विनी नक्षत्रे, तदा पश्चिम दिशि ग्रहा नक्षत्रैः सह एवं गम्यमानं दृश्यते पश्चिम दिशि। परन्तु ग्रहेषु तु गतिः अस्ति। अत्र यदि अश्विनी नक्षत्रं
तदा अत्र भरणी नक्षत्रम ध्यानेन ध्यानेन द्रष्टव्यम्। अत्र पश्चिम दिशि तत्र पश्चिम दिशि अनयोः मेलनं तु करन्यासे दुर्गा सप्तत्यां तु भवत्येव संध्यायामपि। तर्हि अनामिका अङ्गुल्योः मेलनेन अश्विनी नक्षत्रम् इति अनुमीयते। तदा मध्यमा अङ्गुल्योः मेलनेन भरणी नक्षत्रम्। मन्ये अश्विनी नक्षत्रे अद्य चन्द्रस्य स्थितिः, श्वः कुत्र भविष्यति? भरणी नक्षत्रे पूर्वे यद नक्षत्रं तस्मिन् नक्षत्रे स्थिति दिग्गोचरी भविष्यति श्वः। किमर्थं? यतोहि ग्रहेषु गति अस्ति। नक्षत्रेषु या गति अस्ति सा स्वल्पतरा, परन्तु ग्रहेषु तथा नास्ति। तर्हि अत्यधिक तीव्रगामी अस्ति चन्द्रः। अनेनैव कारणेन अद्य चन्द्रः यदि अश्विनी नक्षत्रे दृश्यमानं भवति, श्वः भरणी नक्षत्रे तस्मिन्नेव काले। एवमेव परश्वः कृत्तिका नक्षत्रे एवमेव प्रकारेण ग्रहा अस्मिन् नक्षत्रे क्रमशः अश्विनी नक्षत्रादारभ्य मीनान्तं गणना करोति वा सञ्चरति। वस्तुतः ग्रहेषु गति अस्ति। यः गतिसूचकः, यः गच्छति स ग्रहः, यः गृह्णाति स ग्रहः। कं गृह्णाति? नक्षत्रं वा राशिं गृह्णाति स एव ग्रहः। अद्य चन्द्रः अश्विनी नक्षत्रे अस्ति, श्वः तस्मिन्नेव काले भरणी नक्षत्रे तस्य स्थितिः स्यात्। अनेन ज्ञायते कि ग्रहाः जीयमानाः सन्ति। कियत् जीयमानाः? यावत् लम्बितं नाम अश्विनी नक्षत्रस्य स्थानं तु अत्रैव, परन्तु अद्य चन्द्रस्य दर्शनम्, अद्य नक्षत्रस्य दर्शनं तु अश्विनी नक्षत्रे, श्वः भरणी नक्षत्रे। अश्विनी नक्षत्रं त्यक्त्वा ग्रहाः कुत्र? भरणी नक्षत्रे तस्य दर्शनं भवति। अनेनैव ज्ञायते जीयमानाः ग्रहाः सन्ति। यतोहि पृष्ठे अश्विनी नक्षत्रं परित्यज्य अश्विनी नक्षत्रं त्यक्त्वा भरणी नक्षत्रे तस्य स्थितिः अस्ति। भरणी नक्षत्रं पूर्वे, अश्विनी नक्षत्रं पृष्ठे, पश्चात् वा पश्चिम दिशि। अतः प्रथम पंक्तौ किं प्रदर्शितं? नक्षत्रैः सह ग्रहाः प्रवह वायुना वा अतिज्वात् द्वारा पश्चिम दिशि गम्यमानाः दृश्यन्ते। तेन किं भवति? ग्रहाः जीयमाना, अस्मिन्नेव उपक्रमे ग्रहाः जीयमानाः दृश्यन्ते। तुल्यमेव स्वमार्गः, स्वस्वमार्गे स्वस्वकक्षायां ग्रहाः जीयमाना दृश्यन्ते। जीयमाना नाम जीतः विजेता रूपेण अग्रे गच्छति। श्वः अश्विनी नक्षत्रात् भरणी नक्षत्रे, एवमेव भरणी नक्षत्रात् कृत्तिका नक्षत्रे, कृत्तिका नक्षत्रात् पुनः अग्रे। तेन ज्ञायते ग्रहाणां प्रागतित्वम्। अतः प्रागतित्वं मतस्तेषां भगणैः प्रत्यङ्गति। अनेनैव ग्रहाणां प्रत्यङ्गति भवति, दैनन्दिनी गति भवति। प्रत्येकस्मिन् दिने 24 होरात्मके काले वा 60 घट्यात्मके काले या गति क्रियमाणं भवति सा एव गति भवति प्रत्यङ्गति, दैनन्दिनी गति। यथा अश्विनी नक्षत्रं त्यक्त्वा भरणी नक्षत्रे
चन्द्रस्य स्थिति श्वः भवति इति मन्ये। अनेन ज्ञायते अश्विनी भरणी नक्षत्रोः यावदन्तं तावदेव गति भवति चन्द्रस्य। अनेनैव प्रकारेण अन्येषामपि गतिज्ञानं प्रत्यहं गतिज्ञानं भवितुमर्हति आकाशं दृष्ट्वा। पुनः एकवारं सर्वे ग्रहाः नक्षत्रैः सह निरन्तर प्रवाह वायुना पश्चिम दिशि गम्यमानाः गच्छन्ति वा। तेनेव तस्मिन्नेव उपक्रमे ग्रहाः पश्चिम दिशि यानि नक्षत्राणि तान् त्यक्त्वा या यद् नक्षत्रं तं त्यक्त्वा अग्रे पूर्व दिशि यद् नक्षत्रम् अस्ति तमुपरि गच्छति। यथा अश्विनी नक्षत्रं विहाय भरणी नक्षत्रे, भरणी नक्षत्रं विहाय कृत्तिका नक्षत्रे एवमेव प्रकारेण ग्रहाः चलन्ति, विजेत्री रूपेण चलन्ति, गव्यमानं भवन्ति। नक्षत्राणि पृष्ठे चलन्ति, नक्षत्रेषु ग्रहाणां स्थितिः अतः कथं दृश्यते, पश्चिम दिशि गच्छन्ति इति दृश्यते, परन्तु ग्रहाः तु पश्चिम दिशि गम्यमाने नक्षत्रेषु तान् त्यक्त्वा अग्रे पूर्व दिशि तेषां सञ्चरणं भवति। श्वः एप्लिकेशन् द्वारा इतोपि उपस्थापयामि। अतः प्राग्ग्रहाणां प्राग्गतित्वम् उक्तं, प्रत्यहं गति अपि उक्ता, परिणामवशाद् भिन्ना तद्वशाद् भाने भुन्यते। तेषां ग्रहाणां सूर्यादिग्रहाणां कक्षा सूर्यादारभ्य शनिं यावत् समेषां ग्रहाणां कक्षा पृथक् पृथक् स्यात्। अतः परिणामवशाद् भिन्ना तद्वशाद् भाने भुन्यते, तद्वशात् एव भाने भुन्यते। यदि शनि ग्रहस्य स्थितिं स्वीकुर्मः तदा अद्य शनि ग्रहस्य यथा स्थिति श्वः नामात्रमेव अनयोः अन्तरम्। अतः अनेनैव कारणेन चन्द्रस्य एव उदाहरणं मया स्वीकृतं, शनेः उदाहरणं न स्वीकृतं। वस्तुतः यथा अद्य शनेः स्थितिः अस्ति यस्मिन् नक्षत्रे त्यं त्यक्त्वा श्वः किञ्चित् अग्रे तु अस्ति एव, परन्तु किञ्चिदेव भेदः, किञ्चिदेव अन्तरं, किञ्चिदेव प्रत्यहं गति। अनेन सम्यक्तया ज्ञानं कदाचित् भवितुं नार्हति। उदाहरण स्पष्टार्थम् अनेनैव चन्द्र शीघ्रगामी अस्ति, भूमेः सबसे सर्वाधिक समीपतमम् अस्ति। अनेनैव चन्द्रस्य भ्रमणमपि किञ्चिदेव काले भवति। अनेन अस्मिन् उपक्रमे किं किं जातं, ग्रहाणां कक्षा अपि उक्ता। ग्रहाणां कक्षा कथं, सूर्य यस्मिन् वृत्ते भ्रमति तस्य नाम भवति क्रान्तिवृत्तम्, तस्यैव अपर नाम भवति राशिचक्रम्। राशिचक्रस्य निर्माणं यथा अस्माभिः कल्पितं तस्मिन्नेव चक्रे सूर्यस्य भ्रमणं भवति। सूर्यस्य भ्रमणेन एव तस्मिन्नेव चक्रे सूर्यस्य भ्रमणेन एव राशीनां स्थिति ज्ञानं भवति। तर्हि सूर्य यस्मिन् वृत्ते भ्रमति तस्य संज्ञा भवति क्रान्तिवृत्तम्। अन्ये चन्द्रादितः शनिं यावत् ये ग्रहाः सन्ति तेषां कक्षा अस्ति विमण्डलम्। चन्द्रः चन्द्रविमण्डले, भौमः भौमविमण्डले, बुधः बुधविमण्डले, एवमेव शनिः शनिविमण्डले। सर्वे ग्रहाः स्वस्वविमण्डले सञ्चरन्ति। अतः तेषां परिणामवशात् इत्युक्ते समेषां ग्रहाणां कक्षा पृथक् पृथक् स्यात्, तेनैव नक्षत्राणि भुञ्जन्ते। चन्द्रस्य कक्षा लघ्वी, अतः चन्द्रः शीघ्रतया, यतोहि प्रायः 13 अंशाः चन्द्रस्य दैनन्दिनी इति प्रायः 13 अंशाः। अनेनैव अस्माभिः ज्ञातं
चंद्रः सर्वाधिक समीपे, शनि बहु अधिक दूरे, अतः अनयोः स्थिति द्वारा वा परिणहवशात् कक्षा वैलक्षण्यात् गतौ अपि विलक्षणता दृश्यते। नक्षत्राणां भोगकालः अपि पृथक् पृथक् दृश्यते। वस्तुतः ग्रहा तु तुल्यमेव स्वमार्गाः अपि प्राक् उक्तम्। ग्रहा तुल्यगतिकः गच्छति, प्रत्येकस्मिन् दिने ग्रहा तु समेषां ग्रहाणां समान गति। सूर्य यथा चंद्रः यथा संचरति तद्वतेव शनि। अत्र सा गति का गति द्विधा, अस्मिन् प्रसंगे गति द्विधा प्रदर्शिता। एका गति भवति योजनात्मिका गति, मापनी द्वारा तस्य ज्ञानं भवितुमर्हति। द्वितीया गति अत्र या भवति सा भवति कोणात्मिका, अंशात्मिका गति। तर्हि ग्रहाणां या गति समाना सा भवति योजनात्मिका गति। यथा अद्य चंद्रः यदि 100 योजनात्मकं संचरति, शनि अपि तावदेव चलति इति आदेशः। परन्तु अन्तरं कथं दृश्यते? तर्हि चंद्रस्य कक्षा लघ्वी, अनेनैव 100 योजनात्मके काले अधिकाः अंशाः तत्र गम्यमानाः दृश्यन्ते। परन्तु शनेः कक्षा तु बृहत्तमा कक्षा, तस्यां कक्षायां शनेः योजनात्मिका गति तु 100 योजनात्मकमेव, परन्तु कोणात्मिका गति अंशात् अपि किंचित् न्यूनं, किंचित् स्वल्पमेव। अतः कोणात्मिका गतौ वैलक्षणता दृश्यते, सा एव गति प्रत्यङ्गति इति आदेशः। ध्यानेन पुनः एकवारं। गति द्विधा, योजनात्मिका गति, अपरा गति अस्ति कोणात्मिका अंशात्मिका वा। योजनात्मिका गति तु समेषां ग्रहाणां समाना एव। योजनात्मिका गतौ अभेदः, यथा चंद्रः तथैव सूर्यः तथैव भौमः तथैव बुधः तथैव शनेः। योजनात्मिका गति तो समेषां ग्रहाणां समानाः, परन्तु कोणात्मिका गतौ अन्तरं कथं किमर्थं? यतो हि कक्षा वैलक्षण्यात् ग्रहाणां स्थितिषु अन्तरं। शने कक्षा दूरतमा, चंद्रस्य कक्षा समीपतमा, भूमेः समीपतम कक्षा। अतः चंद्रस्य भ्रमणकालः इति मन्ये, भ्रमणकालः 1000 योजनात्मकं भवति। यदि मापनी द्वारा तस्य मापनं क्रियते, चंद्रस्य 1000 योजनानि भ्रमणमार्गस्य मापनी द्वारा ज्ञानं क्रियते। परन्तु एतस्मिन् 1000 योजनात्मके मापने 60-300 अंशाः। तथा शनेः नास्ति। शनेः बृहत्तमा कक्षा 1000 योजनात्मकं कालं तु अनयोः साम्यं, परन्तु अन्तरम् अस्ति। यदन्तरम् अस्ति तद् कोणात्मिका गतौ एव। अनेनैव ग्रहाणां प्रागतित्वमपि ज्ञायते। तुल्यमेव गति कः, तस्य ज्ञानमपि। कथं ग्रहाः जीयमानाः सन्ति
एतस्मिन् विषयेपि सततं ग्रहा किमर्थं चलन्ति प्रवाहवायुना तस्य ज्ञानमपि ग्रहा कथं दृश्यन्ते नक्षत्र केन सह पश्चिम दिशि गम्यमाना दृश्यन्ते नक्षत्रैः सह गम्यमाना पश्चिम दिशि ग्रहाणां परागतित्वम् अतः तेषां ग्रहाणां परागतित्वं भगणे प्रत्यङ्गति द्वारा भगणानां निर्माणं भवति यतोहि किंचित अद्य एवमेव क्रमेण दैनन्दिनी गतिया भवति तया अनुसारेण एव ग्रहाणां भग्नपूर्ति द्वादश राशीनां भ्रमणपूर्ति वा सप्तविंशति नक्षत्राणां भ्रमणपूर्ति यत्र परिणामवशात् इत्युक्ते ग्रहाणां कक्षा पृथक् पृथक् स्यात् तेषां स्थितिवशादेव नक्षत्राणां भोगकालः दैनन्दिनी गति अनयोः वैलक्षण्यता दृश्यते। एतस्य उपस्थापनं श्वः अपि करिष्यामि यतोहि गंभीरः विषयोऽयम्। एतस्य ज्ञानं यदि आकाशे न कुर्मः तदा कदाचित् विस्मृति भविष्यति। अनेनैव एतत् सम्बन्धि ज्ञानं श्वः पुनः करिष्यामि। हरि ओम्। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति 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 शांतिर्भवतु। नमो नमः मित्राणि। श्वः पुनर्मिलामः।